ॐ वक्रतुंड महाकाय सूर्यकोटि समप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारंभं करिष्यामि सिद्धिर्भवतु मे सदा। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वर गुरु साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। वाक्यकारं वररुचिं भाष्यकारं पतंजलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। वदामि संस्कृतं नित्यं पठामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम्। हरिः ओम्। धन्यवादः महोदय। अद्य सप्तमी विभक्तेः प्रयोगस्य विषयं पश्यामः। तत्र षष्ठी विभक्तेः सम्यक् अवगतं किल? अत्र विभक्तिवल्लरी पृष्ठसंख्या 55 56 तद् अनन्तरं पश्यामः। तत्पूर्वम् अत्र सप्तमी विभक्तिः अकारान्तपुल्लिङ्गे कथं भवति? रामे रामयोः रामेषु। तत्र वाक्यानि वक्तुं प्रयत्नं कुर्मः। प्रथमं गायत्री महोदये। Namaste Mahoday. Namaste. I have to do what? Just I came from the Akaranta Pullingah. Akaranta Pullinga Shabdah. Saptami Vibhakti Prayoga. Okay. You remember, no? Yeah. Yes. I remember. Okay. Suddenly I'm not getting that. That's all. एवं वा? अस्तु, हरप्रसाद महोदय अस्ति वा? One minute. अस्तु, अन्य कोऽपि वक्तुम् इच्छति वा? अहं वदामि। प्रयत्नं माधवी महोदय वदतु। प्रयत्नं करोमि महोदय। आम्रफलानि वृक्षे सन्ति। आम्रफलानि तत्र पुल्लिङ्गशब्दस्य उपयोगं करणीयम्। वृक्षे वृक्षः वृक्षे आम्रफलानि वृक्षे सन्ति। आम्रफले वृक्षयोः स्तः। आम्रफलानि वृक्षेषु सन्ति। सम्यक्। अन्य कोऽपि? रामे वने अटति स्म। रामे वने अटति स्म। ग्रामे वा? रामे वने अटति स्म।
in Rama. You are saying Rama Shabda, right? Yes, ma'am. In Rama. Rame vane atati sma. तत्र रामे इत्युक्ते किं महोदय? रामः वने अटति स्म, तत् सम्यक् भवति किल? तदम् अहं वदामि. The Shashti Vibhakti is Vane, right? Vanam. Vanam is Napumsakalingam. Mahodaya, हाँ, can you tell? एकनिमिषं महोदय, रमेश महोदय. रामयोः राज्यपालनं करोति स्म. न महोदय, तत् सम्यक् नास्ति. एकनिमिषं, गायत्री महोदय भवती वदतु. ग्रन्थालये बहवः पुस्तकानि सन्ति. ग्रन्थालये तत्र बहूनि पुस्तकानि, पुस्तकं नपुंसकलिङ्गशब्दः. बहूनि पुस्तकानि सन्ति. बालकः बालकाः ग्रन्थालयोः सन्ति. जनाः ग्रन्थालयेषु पुस्तकानि आनयति. ग्रन्थालयेषु पुस्तकानि पठन्ति. अग्रे मुरलीधरन् महोदय वा? सूर्यः आकाशे अस्ति. बालकयोः रामलक्ष्मणौ चतुरौ. वृक्षेषु नारिकेलः उन्नतः. अग्रे अहं वदामि. हर्षा महोदय वदतु. पुष्पं तडागे अस्ति. छात्रः पर्वतयोः आरोहति. छात्रः पर्वतयोः आरोहति. पर्वतम् आरोहति अथवा पर्वतौ आरोहति. It's not right. Okay. पुष्पाणि तडागे सन्ति. मन्दिरं दूरे अस्ति. द्विवचने रामयोः फलानि वृक्षयोः सन्ति. महोदय, we can say बालकाः पर्वतेषु वसन्ति. बालकाः वसन्ति. निवसन्ति. अग्रे कल्पना महोदय वदतु.
अहं गजे उत्तिष्ठामि हम्म आवां गजयोः उत्तिष्ठावः हम्म वयं गजेषु उत्तिष्ठामः हम्म अग्रे हीना महोदय स्वः नाट्यगृहं नो सोरी तडागे कमलानि सन्ति विकसन्ति विकसन्ति तडागयोः हंसाः तरन्ति वाहनाः मार्गेषु सञ्चरन्ति वाहनानि नपुंसकलिङ्गः नो मार्गेषु तत् सम्यगेव तत्र वाहनाः इति नास्ति सो वाहना इस् कर्ता वाहनानि Vahanam is Napumsakalingam. वाहनानि मार्गेषु वाहनानि ओके मार्गेषु सञ्चरन्ति सञ्चरन्ति अग्रे कः वदति ऋता महोदये ग्रामे एकः साधकः निवसति खगयोः आकाशे विचरतः खगौ see yes where yes they are flying आकाशे खगौ आकाश two birds are flying in the sky so akasha will get saptami yes means khagau then I have to say khagau वृक्षयोः निवसतः निरीक्षकः विद्यालयेषु निरीक्षणं कुर्वन्ति निरीक्षकाः विद्यालयेषु निरीक्षणं कुर्वन्ति सुन्दरी महोदये वानरः मार्गे गच्छति वानरौ मार्गयोः गच्छतः बालकाः मार्गेषु गच्छन्ति रमेश महोदय पुनः प्रयत्नं करोति वा अग्रे प्रिया महोदय नूपुरं पादे अस्ति नूपुरं पादे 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 अस्ति नूपुरौ तत्र नूपुरः वा नूपुरं वा नूपुरः नूपुरः पादे अस्ति नूपुरौ पादयोः स्तः छात्राः मार्गेषु चलन्ति अग्रे अहमस्मि महोदय महोदय वदतु रामे मम प्रीतिम् अस्ति प्रीतिः अस्ति आपणयोः पुस्तकानि सन्ति मन्दिरेषु रामस्य प्रतिमाः सन्ति अग्रे अहमस्मि निर्मल महोदय वदतु मन्दिरे अर्चकः पूजति मन्दिरयोः अर्चकौ पूजतः मन्दिरेषु अर्चकाः पूजन्ति सम्यक् अन्य कोऽपि अस्ति वा अस्तु अग्रे गच्छामः
अत्र इकारान्तपुल्लिङ्गः हरिशब्दः। इकारान्तपुल्लिङ्गे हरिः, कपिः, कविः एवं। रविः। गायत्री महोदय। गायत्री महोदय अस्ति वा? हर्षा महोदय। किम् अभवत्? No, technique have some time. एवं वा? तत्र हरिः, हरिः, हरिः इत्युक्ते शत्रुः। तदनन्तरम् अद्रिः, अद्रिः इत्युक्ते पर्वतः। गिरिः, गिरिः, गिरिः। महोदय अद्रिः कः? पर्वतः। अद्रि। वैरिः, वैरिः शत्रुः। शत्रुः। एकवाक्यम् अहं वदामि वा? गिरौ मयूराः नृत्यन्ति। गिरौ मयूराः नृत्यन्ति। गिरिषु, गिरिषु मयूराः नृत्यन्ति। गिरौ मयूराः नृत्यन्ति। गिरीषु मयूराः नृत्यन्ति। गिर्योः मयूराः नृत्यन्ति। कः वदति इदानीं? सः ग्रहम् अग्न्यै ध्वंसित, अग्न्यै ध्वंसित। सः ग्रहम् अग्न्यै ध्वंसितः। What did you want to say? His house was destroyed in fire. अग्निना ध्वंसित। अग्निना। Agninam. तत्र in fire will not come. Tasya graha. अत्र हरिषु इति तत्र टङ्कणदोषः अस्ति। हरिषु इति लिखितव्यम्। हर्योः हरिषु। Agnishu, then it will come. Agnishu. Okay. Tasya graha Agnishu. तत्र तृतीयविभक्ति अग्निना ध्वंसितः। Agninath, it won't come as no. in fire. Okay. Aham prayatnam. Okay. Ripo Abhimanyuha Yudhyati. पुनरेकवारं। रिपो अभिमन्युः युध्यति। रिपौ अभिमन्युः युद्धं करोति। युद्धं करोति। तत्र रिपुणा सह इति किल।
रिपुणा सह अहं प्रयत्नं करोमि। करोतु। हरौ मम भक्तिः अस्ति। गिर्योः नो गिर्यौ गिर्यौ गिर्योः वृक्षाः सन्ति। वैरीषु अपि प्रीतिः भवतु। वैरीषु अपि कोपः मास्तु। अहमपि प्रयत्नं करोमि महोदय। अद्रौ पृष्ठः अधिकम् अस्ति। Is it correct? Okay. कविषु कालिदासः प्रमुखः। द्विवचनं पतत्री इत्युक्ते अपि पक्षी एव। पक्षी। पतत्री। अद्रोः खगाः पतन्ति। अद्र्योः खगाः पतन्ति। अग्रे अन्य कोऽपि? रीता महोदय। महोदय अहं प्रयत्नं करोमि। प्रिया महोदय। अग्रिः इत्युक्ते पर्वतः। ऋषिः अग्र्यो वसति। ऋषयः अग्र्योः वसन्ति स्तः। न ऋषयः इत्युक्ते बहुवचनं किल। ऋषिः ऋषि इत्युक्ते द्विवचनं। ऋषि अग्र्योः स्तः। ऋषयः अग्रिषु वसन्ति। अग्रे Shall I? Sorry, go ahead. Go ahead, sir. You are first. अग्नौ शक्तिः अस्ति। अग्नयोः तापः अस्ति। अग्निषु विध्वंसात्मक शक्तिः भवति। सम्यक्। महोदय वो द्विवचनं अग्न्योः। एकवारं पुनरेकवारं। अग्न्योः। न श्रूयते वा? Not sure how to write that. Agniyoh. Agni. Nakaram half. Agnyoho. Yoho. There should be an R also. Rakaram. No, rakaram only when rakaram is there in the word. Oh, Hari shabde rakarah asti. Adri shabde rakarah asti. Agniyoh. अग्नि शब्दे रकारः नास्ति, अतः अग्न्योः। रवि शब्दे रकारः न तत्र रव्योः। अवगतम्? महोदय। अग्रे वदामि मेम्। वदतु महोदय। लक्ष्मीः
हरौ बहु इच्छति या लक्ष्मीः इति नास्ति, लक्ष्मीः। लक्ष्मीः हरौ बहु इच्छति या हरौ हरौ हरिनडतिल् हरौ निवसति। हरौ निवसति हरौ मातृभूमौ प्रीतिः भवतु। भूमि मातृभूमिः एकवचनं महोदय। भूमिः हाँ, स्त्रीलिङ्गशब्दः। ओके ओके वनेषु I don't know. Sorry, leave it. भूपतिः अस्ति इकारान्त पुल्लिङ्गे। अहं प्रयत्नं कुर्मः वा? अतिथिः। No, I'm not able to get that. I'll try later. रविकिरणः रवौ अस्ति। किरणः रवौ। किरणः रवौ अस्ति। किरणो रव्योः स्तः। किरणाः रविषु सन्ति। सम्यक्। अग्रे। Shall I do? अद्रौ सिंहः गर्जति। Then भूपत्योः जनाः, महोदय, how to say they have faith in kings? जनाः विश्वसति। विश्वासः। भूपत्यो विश्वसति। विश्वसति। भूपतयोः जनाः विश्वसन्ति। विश्वस्यन्ति। जनाः विश्वसन्ति। विश्वसन्ति। गिरिषु बहवः आम्रवृक्षाः सन्ति। Can I say, madam? उपयुज्य I can say. आं महोदय। गिरौ हिम भवति। गिरौ एतस्मिन् गिरौ हिमः भवति। हिम means ice. हिमः पतति। हिमः पतति। अच्छा, ओके। गिर्योः बहुवः तडागाः सन्ति। तडागाः सन्ति। गिरेषु बहुवः भिन्न भिन्न खगाः वसन्ति। सम्यक्, बहु सम्यक्। जगत् हरौ एव अस्ति। जगत् हर्योः एव स्तः। जनाः जीवनं रविषु सन्ति। अग्रे प्रीति महोदय। अभवत्। अग्रे गच्छामः वा? I had a question in Sundari Mahodaya's last sentence. What it came? Janaha Ravishu
सुन्दरी महोदय पुनरेकवारं वदतु। जनाः जीवनं रविषु सन्ति। Last sentence, Mahoday. जनानां जीवनं रविषु सन्ति अथवा जनजीवनं। हाँ। अग्रे उकारान्त पुल्लिङ्गः गुरुशब्दः गुरौ गुर्वोः गुरुषु। एवमेव भानुः विष्णुः शम्भुः तदनन्तरं सेतुः इन्दुः सूनुः सूनुः इत्युक्ते पुत्रः तदनन्तरं बन्धुः रिलेटिव् बिन्दुः बिन्दुः इत्युक्ते डाट् Dot. डाट् Dot. dot there is a dot you know Sunuhu is putra. सूनुः इत्युक्ते पुत्रः Putraha. That's a new word. तदनन्तरं शत्रुः शत्रुः इत्युक्ते एनिमि सेतुः I have told वायुः एर् तन्तुः इत्युक्ते थ्रेड तन्तुः see so many words are there. Sindhu. Sindhu is also. Sindhuhu is there. Parashuhu. Parashu is Parashurama. Axe. Panguhu. Panguhu ityukte? Pangum langhayate girim. Panguhu ityukte? Khanjita. One who has no legs. Legs. अस्तु प्रयत्नं कुर्मः वा वेणुः वेणुः इस् फ्लूट् अस्तु कः वदति अहं वदामि महोदय वदतु गरौ मम श्रद्धा अस्ति गुरौ तत्र टङ्कणं गुरौ मम श्रद्धा अस्ति गुरुवोः मम श्रद्धा अस्ति मम इति सम्पूर्णं वक्तव्यं मम श्रद्धा अस्ति गुरुषु मम श्रद्धा अस्ति सम्यक् अग्रे बाहुः बाहु अस्ति किल शोल्डर् तदपि उकारान्तपुल्लिङ्गशब्दः एव अहं वदामि बाहौ वस्त्रमस्ति सेतयोः जनाः सन्ति बिन्दुषु वर्णः अस्ति वर्णः सन्ति वा तत्र द्विवचनं पुनरेकवारं वदतु सेतयोः सेत्वो तत्र सेतौ सेत्वोः सेत्वोः ओ सेत्वोः जनाः सन्ति वकारं should be added सेतौ सेत्वोः सेतुषु so the ta becomes ha setvoh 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 janaah santi bindushu varnah asti varneshu in the bindu color is there
अस्तु अस्तु अग्रे गायत्री महोदय। भीरुः इत्युक्ते Covered. कवर्ड्, भीरुः तदपि उकारान्तपुल्लिङ्गशब्दः एव। अहं प्रयत्नं कुर्मः। हर्षा महोदय। वेणो मम प्रीति अस्ति। वेणोः मम वेण्वोः मम प्रीति स्तः। वेणुषु मम प्रीति सन्ति। मम प्रीतिः अस्ति एव। अस्ति। अहं प्रयत्नं करोमि महोदय। वायौ मलिनम् अस्ति। Dvivachanam is always difficult. I'll first go with Bahuvachanam. जन्तु तदपि उकारान्तपुल्लिङ्गः जन्तुः। Okay. I'll go to Bahuvachanam and come back. Bandhushu Lata Mama Pritaha. Mama Prita. How do I say? In the relatives, Lata is my Pritipatra. Lata Mama Pritipatra. Pritipatra. Sunvoh Rameshah Buddhiman. Agree. Mahoday, can I do? Sindhau bahvah ratnani santi atah ratnakarah iti nama. सम्यक्। महोदय म्यूट् करोतु कृपया। रज्जोः मौक्तिकानां सन्ति। रज्जोः मौक्तिक, there are pearls in rajju thread. Rajju इत्युक्ते not thread, it's a rope. Oh. Tantu is thread. Tantu will go here. Tantoh Moktikanam. No, Moktikani Santi. Then Tarushu Bahva Falani Udbhavanti. Agree. महोदय अहं प्रयत्नं करोमि। महोदय एकं प्रश्नं। तन्तु द्विवचनं तन्त्वोः, right? The va should be va should be added. महोदय एकं प्रश्नं या एकः प्रश्नः अस्ति? एकं प्रश्नं पृच्छामि। एकं प्रश्नं। पिता सूनौ विश्वासम् अस्ति।
Is that right? What did you want to say here? Father has faith in the son. तत्र सूनौ पित्रोः इति पित्रोः विश्वास is the father is having faith, isn't it? So But in the son, but in the son, Mahodaya. In the son. Son will have Saptami. Son will have Saptami. Son will have Saptami. पित्रोः विश्वासः सूनौ अस्ति. पित्रोः विश्वासः सूनौ. Okay. How is it पित्रोः Mahodaya? पित्रोः. पित्रोः. Father's faith is in the son. Pituhu, Like Shashti Vibhakti. Shashti va Mahodaya. Pituhu. Pitaraha will no. Pituhu. No. पितुः विश्वासः. पितुः विश्वासः सूनौ अस्ति. माता पितरौ विश्वासः सून्वोः स्तः. गुरूणां विश्वासः. Okay. सूनुषु सन्ति. I can speak. पांडव बंधौ अर्जुनः शौर्यवान् आसीत्. पांडव बंधौ अर्जुनः शौर्यवान् आसीत्. अतः वीरः आसीत्. Is it right? तत्र षष्ठी भवति. Pandavo mean Arjun. Means it is in from Pandav Bandhu. Arjun was Sauryavan. What is Pandav Bandhu, Mahodaya? What is Pandav Bandhu meaning? Bandeshu. Sorry, it will be a Bandeshu. Bandhushu. It will be Bandhushu. Arjunah Shauryavan. Right? Arjunah Viryavan. Shauryavan. Shauryavan Asit. Can you say that in English, Hina Mahodaya? In Pandav brothers, Arjun was very brave. Among Pandavas, Arjuna. Among Pandavas, Pandavanam Arjunah Viryavan. That's षष्ठी विभक्ति. आम महोदय षष्ठी विभक्ति Many to one is so Saptami is also there. Saptami is also there. Another Bhimasya Bahu. सप्तमी अपि सम्यक्. ज्येष्ठेषु एवम् अपि Bhimasya बन्धुः Bahu. इत्युक्ते किं? बन्धुः इत्युक्ते Pandav Bandeshu. Pandav Bandhushu. Bandhu is relative, right? Bandhu relative. Yeah, that's why I'm No, it is one word. It is one word. What is Pandav Bandhu? What does that one word mean? Means Pandav Bhayo means brothers. तत्र बन्धुषु अर्जुन
हाँ बन्धुषु अर्जुनः तत्र एवं वक्तुं शक्यते बन्धुषु श्रीकृष्णस्य बन्धुषु अर्जुनः प्रीतिपात्रः एवं वक्तुं शक्यते वीरः अथवा शौर्यवान् अथवा then second भीमस्य बाहुवौ अति बलिनौ स्तः बाहुवौ means this is no द्विवचन Bhim's arms were strong, that I wanted to say. Bhimasya bahuvau bahuvoho में अति शक्ति अभवत् अगाधः शक्तिः आसीत् शक्तिः आसीत् रज्जुषु एषः रज्जु प्रबलः अस्ति एषः रज्जुः प्रबलः अस्ति अग्रे मुरलीधरन् महोदय वा अर्जुनस्य गुरो अतीव प्रीति आसीत् राम लक्ष्मणयोः गुरोः विश्वासः आसीत् अस्माकं गुरुषु प्रीति सन्ति अग्रे right महोदय sorry Mahodaya, I will try. मम विश्वासः गुरौ अस्ति विश्वासः गुरौ अस्ति मम विश्वासः गुरोः अस्ति मम विश्वासः गुरुषु अस्ति महोदय एकः प्रश्नः अस्ति is there a rule to change द्विवचनं सिन्धोः then sometimes word comes how to understand this see when the word your root word is ending in rakara like guruhu ru is there guru shabda tada gurvoho when it is ending in any other word any other letter like Vishnuhu, Bhanuhu, Dhatuhu, Shambhuhu. Tatra, it is not ending in Rakara. Then it will be Shambhuvoho, Vishnuvoho, Bhanvoho, Dhatvoho, evam. Means halant will come? Dhatvo. Okay. Tatra, one sutra is there, Paniniya Sutra. I'll search for that sutra and then tell in the next class. Then it will be easier to remember. Right now it is not required, but I'll search for that. Yeah, otherwise I will make mistakes. No, only you have to remember this. When you have the root word ending in Rakara, then it is girau, girvoho, gurau, gurvoho, gurushu, evam.
when other letters are Taru, there. Shatru Shabda is there. Yes. Shatrau, Shatruvoho, Shatrushu. So, Tadanantaram, Taru Shabdam is there. Taruhu. Tarau, Tarvoho, Tarushu. The draw will be ref. Where the root word is ending in Rakara, then it will be Tarau, Tarvoho, Tarushu. Evam. Then Raju will be Rajvoho. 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 Avagatam? Mahoday, how to say dolls? Uttalikaah? Dolls? Uttalikaah? Uttalika. Uttalika strilinga shabdam kila. No, how to say dolls? That is the word for dolls, or is it only puppets? Uttalika, Uttalika. Uttalikaah sopaneshu santi, I wanted to say. Atra. Navaratrau. Navaratrihi. Navaratrau. Bhavati, like, can you see the dolls? Very nice. Very nice. Very nice. Navaratrau. Uttalika. Actually, I have kept one small this dolls on steps. Ahamapi darshayami. Navaratrau. Uttalikaah. Janaah. Uttalikaah. Sopaneshu. Sthapayanti. Sajjikurvanti. Sajjikurvanti. Priti Mahoday, it was beautiful. Very nice. Very nice. Yeah, it was very nice. We do for Sankranti. We do Andhra Deshiyaah. Makara Sankrantau. Uttalikaah Sajjikurvanti. Lighting is also there. share the picture. प्रदर्शनं दक्षिणभारते अधिकमस्ति किल उत्तरभारते उत्थलिकायाः अधिकं नास्ति इति मन्ये उत्तरभारते गर्भाः सन्ति गर्भा गुजरात प्रदेशे गर्भा नवरात्रौ जना गरबा कुर्वन्ति सर्वे एवं वदन्तु किं किं कुर्वन्ति देशे अस्माकं देशे अन्य प्रान्तेषु किं किं कुर्वन्ति कथम् आचरन्ति उत्तर भारते जनाः नवदुर्गा पूजां कुर्वन्ति ते पूजयन्ति नवदुर्गा नवरूपाणि दुर्गाज नवरूपाणि दुर्गायाः नवरूपाणि पूजयन्ति तदनन्तरं ते सप्तशती दुर्गा सप्तशती पाठं कुर्वन्ति सप्तमी षष्ठी सप्तमी अष्टमी विशेष दिवसानि सन्ति भवन्ति सप्तशती पाठ एवं हवन इत्यादि कुर्वन्ति सम्यक् प्रीतिमहोदयायाः उत्थलिकाः तत्र दृश्यन्ते सोपानेषु प्रीतिमहोदये तस्य विवरणं करोतु किं किं का पुत्थलिकाः सन्ति तत्र प्रथम सोपाने मीनाक्षी लक्ष्मी सरस्वती गणेशः विठ्ठल इत्यादीनि
इत्यादयाः पुत्तलिकाः सन्ति। द्वितीयसोपाने वादनं like instrument. वीणावादनं कुर्वती सरस्वती। सरस्वती गणेशः अपि वीणावादनं करोति वा? आम्, बहवः गणेशाः सन्ति। बहु सम्यक्। बहु बहवः सम्यक्। गणेशाः नर्तनं कुर्वन्ति वा? नर्तनं अपि वादनं वादयति अपि। गणेशाः वादनं वादयन्ति। दुर्गा लक्ष्मी सरस्वती अपि अस्ति। तृतीयसोपाने अष्टलक्ष्मीः सन्ति। लक्ष्मीः। चतुर्थसोपाने what is this called? Radha Krishna. दशावतारं। दशावतारः श्री विष्णोः दशावताराः। दशावताराः सन्ति। राधाकृष्ण अपि what is this called in Sanskritam? I don't know. Marapachi. वयं मरपाचि इति वदामः। It is made of wood. काष्टकस्य पुत्तलिका। पंचमे सोपाने what is that called? विपणिः शाकानि सन्ति। नारिकेलः बहूनि शाकानि सन्ति। I don't know if you can see. दृश्यते वा? दृश्यते। Very nice. कति सोपानानि? कति पंच सोपानि सन्ति। पंचसोपानानि। Very beautiful. अस्तु, धन्यवादः। सम्यक् अस्ति। बहु सम्यक् कृतवती। धन्यवादः। अस्तु, अग्रे वेलनी नास्ति तत्र। वेलनी अत्र अस्ति। पाकशालायाम् अस्ति। वेलनी पाकशालाम् अस्ति। सर्वे आगच्छन्तु। what is that called? ताम्बूलं। ताम्बूले स्वीकर्तुं सर्वे आगच्छन्तु। अहम् एकैकं वेलनी ददामि। वेलनी ददामि। Return gift महोदय। There is one story. One poor Brahmin is there. Every day he brings guests for lunch. And his wife is, she is finding it very difficult to manage. So you can write the story in Sanskritam. You try later. So what happens every day? She is trying to tell him that I have no food to eat. All the time I am borrowing from my neighbors. So please stop this. But he won't listen. See, we are doing such a great thing, so you should not do like that. So you should not feel bad about it. So she's fed up with him. So one day what she does,
two people come to their house. That time, this Brahmin, he goes to draw water from the well or something. So she will bring one pestle. She will start doing puja to that pestle. So they are asking, why are you doing puja to this pestle? She says, oh, I don't want to speak. My husband will scold me. They say, no, please tell, we won't tell him. So she says, once he feeds the guests, then he will beat them with a pestle. So they run away. So what the Brahmin comes and asks, where are the guests? She says, no, I don't know. They wanted this pestle. I said, I can't give. My husband won't like it. So they felt bad and went away. So he will take, why did you do like this? Saying so, he'll take the pestle and he will go behind. So by seeing the pestle with the running Brahmin, they are frightened and they run faster. That day onwards, nobody comes and she is left with some food. So this is the story. You can try to write this in Sanskrit. Can we write a twist to the story? Twist with Velani. Why people don't go to P.P. Mohodaya's house? Actually, I shared our Kolu picture from a couple of years ago. I shared it in Signal. I just did. Pashyami. Ahamapi mama छायाचित्रं कक्ष्यानन्तरं प्रेषयामि. Sundari Mahoday has, she has also created something. एक बार दर्शयतु महोदय, Sundari Mahoday. Sundari Mahoday. So, I also have a small Golu, Navaratri. I'll just show you. ओहो. Sundari Mahoday वदतु भवत्याः किं का पुत्तलिकाः सन्ति तत्र? शिवः अस्ति, आण्डाळ्, विश्वरूपदर्शन्. विश्वरूपदर्शनमस्ति. सम्यक्, बहु सम्यक्. Then Durga is there. Durga Devi अपि अस्ति. ताम्बूलं फलानि अस्ति. महिषासुरमर्दिनी अस्ति. शिव पार्वती समेत गणेशः स्कन्दौ अस्ति. स्कन्दः कुत्र अस्ति? Next to Parvati. On the right side. On the right side. Okay. Teacher, students. Then on Apanaha asti. तत्र कृष्णः अस्ति किल? कृष्णः अस्ति. Most of that. Beautiful. अस्तु. मम गुरु अस्ति. अस्तु, अग्रे गच्छामः वा? इदानीम् आकारान्तस्त्रीलिङ्गः सीता शब्दः. सीतायां, सीतयोः, सीतासु. बालिका, बालिकायां,
माला मालायां शाला पाठशाला छाया छाया इत्युक्ते shadow कः वदति गायत्री महोदये वदति वा गुहा गुहा इत्युक्ते केव तदनन्तरं भाषा लैंग्वेज शिला शिला इत्युक्ते रॉक पूर्वं अहम् अहमदाबाद नगरे आसं तत्र एकः शिलालेख इति सोसैटी आसीत् शिलालेख that means it doesn't get spoiled शिलालेखः इति शिला तदनन्तरं विद्या Sorry, what is Shila? Rock. See, that which is written on a rock. Okay. It stays forever. Like our temples. We have such a huge temple architecture. Tat sarvam shilayam kritaha. Yeah, I thought you just mentioned a different meaning. Then tadanantaram Ayodhya akaranta strilingaha Ayodhyayam अस्तु अहं प्रयत्नं करोमि रोटिकायां आलू व्यञ्जनम् अस्ति आलुकस्य व्यञ्जनम् अस्ति व्यञ्जनम् इत्युक्ते फैन् व्यञ्जनम् अस्ति रोटिकायां आलुकस्य व्यञ्जनम् अस्ति रोटिकयोः आलुकस्य व्यञ्जनं स्तः रोटिकासु व्यञ्जनं सन्ति अग्रे लेटल महोदय गायत्री महोदय वदतु पुष्पाणि लतायां विकसन्ति बालिके उत्पीठिकायोः उपविशति उत्पीठिकयोः उपविशतः बालिकाः उत्पीठिकायासु उपविशन्ति सम्यक् तत्र नासिका नोस् तदपि आकारान्त स्त्रीलिङ्गः एव गायत्री महोदय भवत्याः म्यूट् करोतु कृपया प्रयत्नं कुर्मः करोतु महोदय पुष्पाणि मालायां सन्ति सिंहः गुहयोः अस्ति पुष्पाणि मालासु सन्ति अग्रे I can speak. एतस्यां लतायां पुष्पाणि सुन्दराणि दृश्यन्ते
सभयोः जनाः बहुवः सन्ति। एतयोः स्थालिका एतासु स्थालिकेषु स्थालिकासु पुष्टिभोजनम् अस्ति। अग्रे अहं प्रयत्नं करोमि महोदय। नालिकायां पानी न आनयति। नलिकायां पानी न आनयति। जलम सॉरी क्षम्यताम्। नानयति। पुस्तकानि कपाटिकासु सन्ति। अयोः अग्निपेटिकायोः I don't know what is that stick is called. Agnishalaka. Agnishalaka. Okay. अग्निपेटिकायोः अग्निशलाकाः न सन्ति। अग्रे अहं प्रयत्नं करोमि। पाकशालायां वेलनी अस्ति। बहूनि बहवः अस्ति। बहूनि अस्ति। बहवः न बहुनि न सन्ति। एकमेव। पेटिकयोः बहूनि वेलन्यः सन्ति। बहूनि इति नास्ति वा, वेलनी स्त्रीलिङ्गशब्दः, अतः बहवः वेलनी सन्ति। वेलन्यः सन्ति। आम् सारी। पेटिका then petikasu how do you say like petikasu ananta velanyah santi. Ananta infinite. प्रीति महोदये सर्वेषां कृते आनीतवती किल, अतः कथा संपूर्णं भवति now. कथा अपूर्णः अस्ति। पेटिकाः दृष्ट्वा सर्वे धावन्ति। भवान् एव धावतु। सर्वे नास्ति। सर्वे पुरुषाः धावन्ति। सम्यक्। एकं नगरात् अन्य नगरे गच्छन्ति। मुरलीधरन् महोदय वदतु। राममन्दिरम् अयोध्यायाम् अस्ति। स्थालिकयोः अन्नं परिवेशयतु। महिलासु एषा सम्यक् गायति। सम्यक्।
अग्रे नासिकायां नासाभरणम् अस्ति जङ्घयोः बालिके स्तः मृदु मुद्रासु विद्यालयस्य नाम अस्ति अग्रे कल्पना महोदये वदतु एषा शिलायां पिपीलिकाः सन्ति अहं मयं वस्त्राणि पेटिकयोः स्थापयामि महिलासु पुत्राः विदेशे वसन्ति अन्तिमवाक्यं पुनरेकवारं वदतु महिलासु पुत्राः विदेशे वसन्ति महिलासु पुत्राः so it is षष्ठी no षष्ठी it is महिलासु महिलाओं में no महिलानाम in mahila you're saying okay sorry that won't come अन्यत् किमपि वदतु okay in महिलासु सीता श्रेष्ठा okay महिलासु सीता श्रेष्ठा अग्रे सुंदरी महोदय ऋता महोदय रमेश महोदय I will try. शिशुः दोल्यां निद्राति बालकौ नद्यां तरतः बालकाः नदीषु तरन्ति अत्र आकारान्त स्त्रीलिङ्गः Pardon? आकारान्त स्त्रीलिङ्गे वक्तव्यं नदी ईकारान्त स्त्रीलिङ्ग ओके विद्यालयां बालकौ विद्यालय पाठशालां पठन्ति पाठशालयोः पठन्ति अग्रे रमेश महोदय अहं वदतु महोदय वर्षायां धरा हरितवर्णः भवति गुहयोः साधनां कुरुतः भाषासु संस्कृत भाषा देवभाषा इति वदन्ति रमेश महोदय सुंदर पुष्पाणि लतायां सुन्दरमस्ति सीतासु अग्रे अग्रे कोऽपि वदति वा अग्रे गच्छामः ईकारान्त स्त्रीलिङ्गः नदी शब्दः नदी एवं नारी
तदनन्तरं जननी स्त्री वाणी देवी एतत् सर्वं भवति लेखनी अंकनी लेखनी लेखनी पत्नी राज्यपालः राजधान्यां तिष्ठति राजधान्यां तिष्ठति अग्रजौ भगिन्योः स्नेह्यति महिलाः नदीषु स्नान्ति अग्रे हर्षा महोदय जनन्यायां मम प्रीति भवति पुनरेकवारं जनन्यां मम प्रीति भवति बालकाः नद्योः तरन्ति नौका नदीषु तरन्ति नौकाः नदीषु तरन्ति हिना महोदय one minute. दासी नारी नद्यां नौकाः तरन्ति नद्योः गंगा गंगा विशाला अस्ति नदीषु भिन्न भिन्न जलचराः सन्ति जलचराः इति नास्ति जलचराः सन्ति अग्रे कल्पना महोदय लेखन्यां मषि न अस्ति बहुवचनम् आवां देवीनां भक्ति प्रदर्शयामः बहुवचनं द्रव्यौ रसाः स्तः मेकिंग सेंस द्रव्योः रसाः स्तः रसे स्तः अहं प्रयासं करोमि ओके गो अहेड sorry having difficulty but aham nadyam snatum na ichchami yeah I'll pass मुरलीधरन महोदय मषि लेखन्याम् अस्ति जलं द्रोण्योः स्तः
जलं जले जलम् अस्ति जलं जले स्तः जले द्रोण्योः स्तः मीनाः नदीषु सन्ति अग्रे निर्मल महोदय वेलन्यां शक्तिः दृष्ट्वा पुरुषः न धावन्ति महिला दृष्ट्वा धावन्ति महिलां दृष्ट्वा धावन्ति. Now I should make amends also. Can't always criticize. So it's a bahuvachana first. Narishu dhairyam asti. And what do you say grace in kripa? Grace, not kripa like that. I wanted to say dancers, like two dancers, they are graceful. तत्र नर्तनं शोभायमानं. Okay. नर्तक्योः शोभा स्तः. नर्तक्योः अस्तु इदानीं रम्यता. रम्यता अस्ति. ओके. अग्रे प्रीति महोदय. मार्जन्यां मम नाम अस्ति. योजन्योः पत्रसूच्यः नास्ति. वर्णलेखनीषु भिन्न वर्णाः सन्ति. प्रिया महोदय. Mहोदय, I want to say Gaja, elephants are given bath in the river. So how do I say Gajaha? Giving bath, how do I say that? Nadyam Gajasya snanam karayanti. Oh, karayati. Karoti is doing taking bath. Snanam karoti. Snanam karayanti. Giving bath to somebody. Karayati. Nadyam Gajaha Snanam Karayati. Gajasya. Nadyam Gajasya Snanam Karayati. Dugdam Kupyoho Asti. Gajaha Nadishu Snanam Karayanti. Gajanam Snanam Nadishu Karayanti. Okay. Ramesh Mahoday. महिला नद्यां जलम् आनयति. महिलाः नद्याः जलम् आनयति. तत्र पञ्चमी आगच्छति किल? अस्तु चिन्तयतु. ऋता महोदय. नार्यां सीता श्रेष्ठा. देव्यो दुर्गा शक्ति प्रतीकः अस्ति. दासीषु मंथरा कुटिल बुद्धि आसीत्. कुटिला आसीत्. सुंदरी महोदय. बालकः
नद्यां स्नाति वस्त्राणि द्रोण्यौ सन्ति बालकाः नदीषु तरन्ति। रमेश महोदय अन्यत् किमपि वक्तुम् इच्छति वा? नदीषु जलेषु पूजां करोति। नदीषु जलेषु पूजां करोति। द्विवचनं। महिलाः नद्योः तरन्ति। अस्तु, इदानीं समयः अभवत्, कक्षां समापयामः, अग्रिमकक्षायां मिलिष्यामः। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ। धन्यवादः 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 महोदय। धन्यवादः महोदय। सर्वेभ्यः